श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 34 सर्गः। ततः शूर्पणखां क्रुद्धां ब्रुवन्तीं परुषं वचः अमात्यमध्ये संक्रुद्धः परिपप्रच्छ रावणः। कश्च रामः कथं वीर्यः किं रूपः किं पराक्रमः किमर्थं दण्डकारण्यं प्रविष्टः सुदुरासदम्। आयुधं किं च रामस्य निहता येन राक्षसाः खरश्च निहतः संख्ये दूषणस्त्रिशिरास्तथा। तत्त्वं ब्रूहि मनोज्ञाङ्गी केन त्वं च विरूपिता। इत्युक्ता राक्षसेन्द्रेण राक्षसी क्रोधमूर्च्छिता। ततो रामं यथा तत्त्वम् आख्यातुम् उपचक्रमे। दीर्घबाहुर्विशालाक्षः क्षीरकृष्णाजिनाम्बरः कन्दर्पसमरूपश्च रामो दशरथात्मजः। शक्रचापनिभं चापं विकृष्य कनकाङ्गदम् दीप्तान् क्षिपतिनाराचान् सर्पानिव महाविशान्। नाददानं शरान् घोरान् न मुञ्चन्तं शिलीमुखान् न कार्मुकं विकर्षन्तं रामं पश्यामि संयुगे। हन्यमानन्तु तत्सैन्यं पश्यामि शरवृष्टिभिः इन्द्रेणेवोत्तमं सस्यम् आहतं त्वश्मवृष्टिभिः। रक्षसां भीमरूपाणां सहस्राणि 14 निहतानि शरैस्तीक्ष्णैः तेनैकेन पदातिना। अर्धादिकमुहूर्तेन खरश्च सह दूषणः ऋषीणामभयं दत्तं कृतक्षेमाश्च दण्डकाः। एकाकथञ्चिन्मुक्ताहं परिभूय महात्मना स्त्रीवधं शङ्कमानेन रामेण विदितात्मना। भ्राता चास्य महातेजाः गुणतस्तुल्यविक्रमः अनुरक्तश्च भक्तश्च लक्ष्मणो नाम वीर्यवान्। अमर्षी दुर्जयो जेता विक्रान्तो बुद्धिमान् बली रामस्य दक्षिणो बाहुः नित्यं प्राणो बहिश्चरः। रामस्य तु विशालाक्षी पूर्णेन्दुसदृशानना धर्मपत्नी प्रिया भर्तुः नित्यं प्रियहिते रता। सा सुकेशी सुनासोरुः सुरूपा च यशस्विनी देवतेव वनस्यास्य राजते श्रीरिवापरा। तप्तकाञ्चनवर्णाभा रक्ततुङ्गनखी शुभा सीता नाम वरारोहा वैदेही तनुमध्यमा।
नैव देवी न गन्धर्वी न यक्षी न च किन्नरी नैवं रूपा मया नारी दृष्टपूर्वा महीतले यस्य सीता भवेद्भार्या यं च हृष्टा परिष्वजेत् अतिजीवेत् स सर्वेषु लोकेष्वपि पुरन्दरात् सा सुशीला वपुः श्लाघ्या रूपेणा प्रतिमा भुवि तवानुरूपा भार्या स्यात् त्वं च तस्यास्तथा पतिः तां तु विस्तीर्णजघनां पीनश्रोणीपयोधरां भार्यार्थे च तवानेतुम् उद्यताहं वराननाम् विरूपितास्मि क्रूरेण लक्ष्मणेन महाभुजा तां तु दृष्ट्वाद्य वैदेहीं पूर्णचन्द्रनिभाननां मन्मथस्य शराणां वै त्वं विधेयो भविष्यसि यदि तस्याम् अभिप्रायः भार्यार्थे तव जायते शीघ्रमुद्रियतां पादः जयार्थमिह दक्षिणः कुरु प्रियं तथा तेषां रक्षसां राक्षसेश्वर वधात् तस्य नृशंसस्य रामस्याश्रमवासिनः तं शरैर्निशितैर्हत्वा लक्ष्मणं च महारथं हतनाथां सुखं सीतां यथावदुपभोक्ष्यसि रोचते यदि ते वाक्यं ममैतद्राक्षसेश्वर क्रियतां निर्विशङ्केन वचनं मम रावण विज्ञायेहात्मशक्तिं च ह्रियताम् अबलाबलात् सीता सर्वानवद्याङ्गी भार्यार्थे राक्षसेश्वरा निशम्य रामेण शरैरजिह्मगैः हताञ्जनस्थानगतान् निशाचरान् खरं च बुद्ध्वा निहतं च दूषणं त्वमत्र कृत्यं प्रतिपत्तुमर्हसि इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 34 सर्गः।